हरिः ओम उत्पद्य स्वाग्ने प्रतिजाग्रे हितवमिष्टापूर्ते सग्गो सृजेथामयञ्च अस्मिन् सदस्थे अद्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदत यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तन्न विदुःसुराः सुरगणा देवाय तस्मै नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि त्वाङ्गन्धर्वा अकडौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोकधे सोमो राजा विद्वान्यक्ष्मादमुच्यत चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि कुलायिनी घृतवती पुरन्धिः स्योने सीदसदने पृथिव्याः अभित्वा रुद्रावसवो गृह्णन्त्विमा ब्रह्मपीभिः सौ भगायाश्विनाध्वर्जुषा दयतामि हत्वा हरिद्रादि सकलसौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि। ऋतुकालोद्भवपुष्पं समर्पयामि सुमाल्यानि सुगन्धीनि मालत्यादीनि वै प्रभो मया नीतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भवपुष्पाणि समर्पयामि सायंकाले नैवेद्यः। अन्नपतेन्नस्य नो देशनमीवस्य सुखमिनः प्रप्रदातारन्तारिक ऊर्जन्नो देहि द्विपदे चतुष्पदे चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय